रामं रम्यं व्यापकरूपं प्रणतोऽस्मि। रामं रम्यं व्यापकरूपं प्रणतोऽस्मि। रामं प्रातर्ब्राह्ममुहूर्ते स्मरणीयं रामं मध्ये क्षणदाकाले भजनीयं रामं कालातीतमखण्डं निजबोधं रामं रम्यं व्यापकरूपं प्रणतोऽस्मि। रामं ह्येकं पूर्णप्रकाशं घननीलं रामं सत्यं पद्मसमानं कमनीयं रामं ध्येयं ज्ञेयमजस्राक्षररूपं रामं रम्यं व्यापकरूपं प्रणतोऽस्मि। रामं ब्रह्माच्युतशिववन्दं जपनीयं रामं वेदत्रयभजनीयं स्तवनीयं रामं नित्यं चिद्घनरूपं प्रणवाख्यं रामं रम्यं व्यापकरूपं प्रणतोऽस्मि। रामं सीताकान्तसमाख्यं सुखरूपं रामं ज्येष्ठं लक्ष्मणपूज्यं रघुनाथं रामं शत्रुघ्नस्य सुपूज्यं भरतस्य रामं रम्यं व्यापकरूपं प्रणतोऽस्मि। रामं सर्वान्तर्गतरूपं रमणं च रामं नीलं पङ्कजनेत्रं वदनं च रामं दिव्यं नीलसरोजै समरूपं रामं रम्यं व्यापकरूपं प्रणतोऽस्मि। रामं हस्ते बाणधनुष्कं रमणीयं रामं पीताम्बरपरिधानं सुखदं च रामं भक्तत्राणपरं तं परमेशं रामं रम्यं व्यापकरूपं प्रणतोऽस्मि। रामं जाग्रत् स्वप्नसुषुप्त्यादिकभिन्नं रामं कामक्रोधमदाद्ये रहितं च रामं शुद्धं चिद्घनरूपं श्रुतिवेद्यं रामं रम्यं व्यापकरूपं प्रणतोऽस्मि। रामं बुद्ध्यन्तर्गतबिम्बं बहुरूपं रामं सत्यज्ञानमनन्तं विमलं च रामं शुभ्रं तिमिरातीतं सूर्यसमं रामं रम्यं व्यापकरूपं प्रणतोऽस्मि। रामनामामृतं दिव्यं पवित्रं पुण्यदायकम् अर्पयाम्यष्टकं रामं प्रसन्नो भव सर्वदा। इति श्रीरामाष्टकस्तोत्रं सम्पूर्णम्।